जगन्नाय च बुद्धाय च नमः सोऽभ्यात् प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसन्याय च नमः ऊर्जाय च खल्वाय च नमो वन्याय च कक्षाय च नमः सर्वा च प्रतिसर्वाय च नमः आसुफेणाय च नमः सूराय च ववेदिने च नमः बिल्मने च कवचने च नमः वर्मणे च वरुधिने च नमः सुताय च सुतसेनाय च नमः दुन्दुभ्याय च हरण्याय च नमः कृष्णवेङ्कटरमणाय च नमो निघान्त्रिणे कुदमते नमस्ते कृणे सुधन्वने च नमः सुत्याय च पथ्याय च नमः काठ्याय च नीप्याय च नमः कुल्लाय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः गोप्याय च वैद्याय च नमः दीर्घ्याय च तल्काय च नमः दीर्घ्याय च विदित्याय च नमः वार्जाय च वार्घ्याय च नमः वाक्याय च रेस्माय च नमो वास्तुभ्याय च वास्तुपाय च नमः क्षोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे सुपसुपतये च नमः ग्रीवधाय च दूरे वधाय च नमो हन्त्रे च हनियसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः वार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीभ्याय च सत्याय च फेन्याय च नमः सिगत्याय च प्रपज्याय च नमः किगुंसिलाय क्षणाय च नमः कपदिने च पुलस्तये च नमः हिरण्याय च प्रपथ्याय च नमः वार्जाय च गोष्ठाय च नमस्तल्प्याय च रज्जाय च निवेक्षाय च नमः काक्याय च गवरेष्ठाय च नमः सुस्याय च हरित्याय च नमः भागुंसभ्याय च रजस्याय च नमो लोप्याय चोलभ्याय च नमः ऊर्गाय च सूर्व्याय च नमः वर्णाय च पर्णसदाय च नमः विघ्नदते प्रकृतते च नमः इकुगोधनर्गदशवो नमो नमो वाहकिरीकेभ्यो गुङ्गदैभ्यो नमो विष्णुकेभ्यो नमो विष्णुवद्गेभ्यो नमः आनहरतेभ्यः दापेन्द्रस्पते दरिद्रनीललोहित आसां प्रजानां भीमालुङ्गमोचनः किञ्चनाममद इमा रुद्राय तपसे कपतिरेक्षयद्वीराय प्रवराय महीमते यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं गाते रुद्रशिवा तनोः शिवा विश्वावेकजे दयानो मृडजीवसे परीनो रुद्रसहितुर्वणक्तपरत्वे कक्षतिर्मतिर्गायोः अवस्थिरामगवस्तनकवीजुष्टोकाय तनयाय मृडा मेजुष्टमसि वतमसि वो नः सुमना भव परमे वृक्ष आयुधन्निराय कृतिं वसान आचरा विनाकं विप्रदागैः विकीर्द्रविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यवस्मन्निवपन्तु आसामी भगवः पराचीनामुखाकृते असङ्ख्याता सहस्राणि जे रुद्रा हरिभूम्याम्ब एकाग्ं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महतविणेन्दर्क्षे भवा हरिः एकाग्ं सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः सितिकण्ठादिवगुं रुद्र उपसृताः एकाग्ं सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः सितिकण्ठाः सर्वा अधः क्षमाचराः एकाग्ं सहस्रयोजने ये वृक्षेभ्यो सुस्मिञ्जराय नीलग्रीवा विलोहिताः एकाग्ं सहस्रयोजने वधन्वानि तन्मसि ये भूतानामधिपतयो विशिखासः कपर्दिनः एकाग्ं सहस्रयोजने वधन्वानि तन्मसि एकाग्ं सहस्रयोजने वधन्वानि तन्मसि प्रचरन्ति शिखाः सानिखङ्गिणः
तेघागं सहस्रयोजने वधन्वानि तन्मसि येनेघो विविधन्ति पात्रे कुप्पिवदो जनान तेघागं सहस्रयोजने वधन्वानि तन्मसि ज एतावन्तस्य भूयानि सौरदापितस्तिरे तेघागं सहस्रयोजने वधन्वानि तन्मसि रुद्रेभ्यो जेदिविजेखम्बर्खमिकवः तेभ्यो दश दक्षिणा दश प्रदीचिर्दशोदीचिर्दशोद्वाः द्विष्टितमेघाञ्जं मे तत्त्वः नमोऽस्तु रुद्रेभ्यो जे अन्तरिक्षे ये गाम्बादिकवः तेभ्यो दश दश दक्षिणा दश प्रदीचिर्दशोदीचिर्दशोद्वाः तेभ्यो नमो अस्तु तेन वन्तु तेन मृडयन्तु तेयं दिक्मा यस्य नो द्वेष्टितमेघाञ्जं मे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां देखामन्नमिकवः तेभ्यो दश प्राची दश दक्षिण दश प्रतीची दशोदीची दशोद्वाः तेभ्यो नमो अस्तु तेन वन्तु तेन मृडयन्तु तेयं दिक्मा यस्य नो द्वेष्टितमेघाञ्जं मे दद्मः